ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुदरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं सप्तमस्कन्ध त्रयोदशोऽध्यायः। ज्योतिधर्म निरूपण एवं अवधूत प्रह्लाद संवाद। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। नारद उवाच कल्पस्त्वेवं परिव्रज्य देहमात्रावशेषितः ग्रामैकरात्रविधिना निरपेक्षश्चरेन्महिम्। बिभ्रूयाद्यसौ वासः कौपिन्याच्छादनं परं त्यक्तं न दण्डलिङ्गादेरन्यत् किञ्चिदनापदे। एक एव चरेत् भिक्षुरात्मा रामो नोपाश्रयः सर्वभूत सुहृत्सन्तो नारायणपरायणः। पश्येदात्मन्यदो विष्णुं परे सदसतोऽव्यये आत्मानं च परं ब्रह्म सर्वत्र सदसन्मये। सुप्त प्रबोधयो स्पन्दात्मनो गतिमात्मतृ पश्यन् बन्धं च मुख्यं च मायामात्रं न वस्तुतः। नाभिनन्देत् ध्रुवं मृत्युम् अध्रुवं वास्यजीवितं कालं परं प्रतीक्षेत भूतानां प्रभवाप्ययम्। नासत् शास्त्रेषु सज्जेत नोपजीवेत जीविकां वादवादांश्चेत् तर्कान् पक्षं कं च न संश्रयेत्। न शिक्षा ननुबध्नीत ग्रन्थान्नैवाभ्यसेत् बहुन् न व्याख्याम् उपयुञ्जीत नारम्भानारभेत् क्वचित्। न जतेराश्रमः प्रायो
धर्महेतुर्महात्मनः शान्तस्य समचित्तस्य बिभ्रूयादथवा त्यजेत्। अव्यक्तलिङ्गो व्यक्तार्थो मनुष्योन्मत्तबालवत् कविर्मूकमदात्मानं सदृष्ट्या दर्शनयेन्नृणाम्। अत्राप्युदाहरन्तीम् इमेदाहरन्तीम् अमीतिहासं पुरातनं प्रह्लादस्य च संवादं मुनिराजगरस्य च। तं शयानं धरोपस्थे काव्यज्यां सहसानुनि रजस्फुलैस्तनु देशैर्निर्गूढबलतेजसम् ददर्श लोकान् विचरन् लोकतत्त्वविवित्सया मृतो महत्यैः कतिपयैः प्रह्लादो भगवत्प्रियः। कर्मणा कृतिभिर्वाचा लिङ्गैर्वर्णाश्रमादिभिः न पीदन्ति जनां जम्बैः सोऽसावीति न वेति च। तं नत्वा भर्जविधिवत् पादयोः शिरसा स्पृशन् विविस्तूरीदमप्राख्यन् महाभागवतोऽसुरः। बिभर्षिकायं पीयमानं सद्यो भगवान् यथा वित्तं चैवोद्यमभक्तां भोगो वित्तमतामिह। भोगिनां खलु देहायं पीबा भविर्भवति नान्यथा। बिभर्षिकायं पीबानं सद्यो भगवान् यथा वित्तं चैवोद्यमभक्तां भोगो वित्तवतामिह। भोगिनां खलु देहोऽयं पीबा भवति नान्यथा। न ते शयानस्य निरुद्यमस्य ब्रह्मन्हार्थो जत एव भोग अभोगिनोऽयं तव विप्रदेह विभाजतस्तं वदनः क्षमं चेत्। कविः कल्पो निपुणदृक् चित्रप्रिय कथः समः लोकस्य कुर्वतः कर्म शेषे तद्विखितापि वा। नारद उवाच स इत्थं दैत्यपतिना परिपृष्टो महामुनिः स्वयमानस्तमभ्याह्य तद्भागमृतजन्त्रितः। ब्राह्मण उवाच वेदेदमसुरं श्रेष्ठ भवान्नन्वार्जसं यतः इहो परं नॄणां वदन्यध्यात्मचक्षुषा। यस्य नारायणो देवो भगवान् हृद्गतः सदा भक्त्या केवलया ज्ञानं धूनोति ग्रन्थमर्कवत्। अथापि ब्रूमहे प्रश्नान् तव राजन् यथा श्रुतं सम्भावनीयो हि भवान् आत्मनः शुद्धिमिच्छिताम्। कृष्णया भववाहिन्या योगैः कामैरपूरया कर्माणि कार्यमाणोऽहं नानायोनिषु योजितः। यदृच्छया लोको इमं प्रापितः कर्मभिः भ्रमन् स्वर्गापवर्गयोर्द्वारं तिरश्चां पुनरस्य च। अत्रापि दम्पतीनां च सुखायानपनुत्तये कर्माणि कुर्वतां दृष्ट्वा निवृत्तोऽस्मि विपर्ययम्। सुखमस्यात्मनो रूपं सर्वेह परतिस्तनुः मनः संस्पर्शान् दृष्ट्वा भोगान् स्वप्स्यामि संविशन्। इत्येतदात्मनः स्वार्थं सन्तं विस्मृत्य वै पुमान् विचित्रामसति द्वैते घोरामाप्नोति संस्कृतिम्। जलं तदुद्भवैश्चन्नं हित्वाग्न्यो जलकाम्यया मृगतृष्णाम् उपाधावेत् यथान्यत्र सदुत्रस्वतः। देहादिभिः देवतन्त्रैरात्मनः सुखमीहत दुःखात्ययं चानिशस्य क्रियामोघः कृतः। आध्यात्मिकादिभिर्दुःखैरविमुक्तस्य कर्हिचित् मर्त्यस्य कृच्छ्रपोनतैरतः हि कामैः क्रियेत्यम्।
पश्यामि धनिनां क्लेशं लुब्धानामविजितात्मनां भयात् अलब्धनिद्राणां सर्वतो अभिशङ्किनाम् राजतश्चोरतः शत्रुः स्वजनात् पशुपक्षितः अर्थिभ्यः कालतः स्वस्मान् नित्यं प्राणार्थवद्भयम् शोकमोह भयक्रोध रागैक्लैव श्रमाद्रयः जन्मुला स्युनृणां जह्यात् स्पृहां प्राणार्थयोर्बुधः मधुकार महासर्पौ लोकौस्मिन्नो गुरुत्तमो वैराग्यं परितोषं च प्राप्तादशीक्षया वयं विरागः सर्वकामेभ्यः शिक्षितो मे मधुव्रतात् कृष्णाप्तं मधुवद्वित्तं हत्वाप्यन्यो हरत्पतिम् अनीह परितुष्टात्मा जदृच्छोपनतादहं नो ते न ते चैव वहानि महाहिरिव सत्त्ववान् क्वचित् अल्पं क्वचित् भूरि भुञ्जन्नं स्वादु वा क्वचित् भूरि गुणोपेतं गुणहीनं उत क्वचित् श्रद्धयोपाहृतं क्वापि कदाचिन्मानवर्जितं भुञ्जे भुक्त्वाथ कस्मिंश्चित् दिवानक्तं दधृच्छया क्षौमं दुकुलं अजिनं क्षीरं वल्कलमेव वा वसेन्यद्यपि सम्प्राप्तं दृष्टभुक् तुष्टिधीरहम् क्वचित् सयेधरोपस्थे तृणपर्णास्म भस्मसु क्वचित् प्रासादपर्यङ्के कशिपौ वा परेच्छया क्वचित् स्नातोऽनुलिप्ताङ्गः सुवासास्यक् स्नग्नविलम्बितः रथे भाष्यैचरे वापि दिग्वासाग्रहवद्विभो नाहं निन्दे न च स्तौमि स्वभावविषमं जनम् एतेषां श्रेयोआशासे उतैकात्म्यं महात्मनि विकल्पं जुहुवा चित्तौ तां मनस्यार्थविभ्रमे मनोवैकारिके हुत्वा तन्मायायां जुहोत्यनु आत्मानुभूतौ तां मायां जुहुयात् सद्यदृङ्मुनिः ततो निरीहो विरमेत् स्वानुभूत्यात्मनि स्थितः स्वात्मावृत्तं वयत्थं ते सुगुप्तमपि वर्णितं व्यपेतं लोकशास्त्राभ्यां भवान् हि भगवत्परः नारद उवाच धर्मं पारमहंसं वै मुने श्रुत्वा सुरेश्वरः पूजयित्वा ततः प्रीत आमन्त्र्य प्रददौ गृहम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिर-नारद-संवादे जतिधर्मे त्रयोदशोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।